इदानीं किं भवति, स्वर्थ एकत्वस्य चैत्रे अन्वयः एकत्व विशिष्टस्य चैत्रस्य ता प्रत्यार्थे कृतौ अन्वयः कृतेश्च जन्यत्व संबंधेन गमधात्वर्थे व्यापारे तस्मिन्नेव व्यापारे संयोगस्य अनुकूलत्व संबंधेन अन्वयः वर्तमान कालस्य अत्र धात्वर्थ व्यापारे अन्वयः। पुनः तस्य धात्वर्थ व्यापारस्य जन्यत्व संबंधेन ते प्रत्यार्थे फले अन्वयः फलस्य च ग्राम पदार्थे आश्रयता संबंधेन अन्वयः। आहत्य यैस्तावत् फलस्य द्वेधा भानमिष्यते तन्मते बोधः भवति एकत्व विशिष्टः यः चैत्रः तन्निष्ठा या कृतिः तज्जन्यः संयोगजनकः वर्तमानकालिकः यः व्यापारः तज्जन्यः यः संयोगः तदाश्रयः एकत्व विशिष्टः ग्रामः इति बोधः जायते। एतन्मते इदं भाति विशिष्य गदाधराचार्यस्य गदाधरभट्टस्य व्युत्पत्तिवादकारस्य मते यत्र ती प्रत्यार्थः कृतिर्नास्ति अपितु फलं वर्तते तादृशे स्थले ते प्रत्यार्थः वर्तमानादिकालः नैव कृतौ अन्वेति। यतो हि प्रत्यार्थस्य कालस्य स्ववाचक प्रत्यार्थ कृतौ अन्वयः यत्र च स्ववाचक प्रत्यार्थ कृतौ अन्वयः न संभवति तत्र प्रकृत्यर्थे धात्वर्थेव अन्वयः भवतीति भाति। किन्तु क्वचित् क्वचित् इदमपि मतं प्राप्यते चैत्रेण इत्यत्र ता प्रत्यार्थः या कृतिः तस्यां कृतौ एव कालस्य अन्वयः। कुत्र इदं मतं प्राप्यते भवन्तः सर्वे विद्वांसः सन्ति। अद्य अस्माभिः जगदीश तरकालंकारेण रचितः यस्तावत् ग्रन्थः अरे यार इतना लोग क्या बताएं इसमें। पुनः पुनः व्यवधानं जायते। अत्र जगदीश तरकालंकारेण रचितः यस्तावत् शब्दशक्ति प्रकाशिका ग्रंथः तम ग्रंथं पश्यामश्चेत् इदं मतं तत्र प्राप्यते। तन्मते तत्र किं भवति पूर्वमहं प्रतिपादयामि। यथा अस्माभिः श्रूयते तिङ् प्रत्यार्थः कृति नैयायिकानां मतं, तर्हि जगदीशस्य मते कर्तृप्रत्ययस्थलं भवेत् कर्मप्रत्ययस्थलं वा भवेत् सर्वत्रैव तिङर्थः कृतिः तैः अङ्गीक्रियते। चैत्रेण ग्रामः गम्यते इत्यत्र शब्दशक्ति प्रकाशिकाकारस्य मते ते प्रत्यार्थः कर्मत्वं कर्तृत्वम् उभयं तैः अङ्गीकृतम्। तन्मते वर्तमानकालस्य कर्तृप्रत्ययस्थलं भवेत् कर्मप्रत्ययस्थलं वा भवेत् सर्वदा कृतौ एव वर्तमानकालस्य अन्वयः भवति। इदानीं शनैः शनैः अहं वच्मि, भवता ध्यानेन इदं श्रोतव्यम्। अत्र किं भवति, चैत्रेण ग्रामो गम्यते इत्यत्र शब्दशक्ति प्रकाशिकाकारस्य मते ते प्रत्यार्थः कर्मत्वं कर्तृत्वञ्च। चैत्रेण इत्यत्र या खलु तृतीया सा तृतीया कृतिं न ब्रूते, अपितु तृतीयार्थः
आश्रयत्वम् एकत्वञ्च। इदानीं कथमन्वयः? गम्यते इत्यत्र ते प्रत्यार्थः कर्मत्वम् अथ च कर्तृत्वम् उभयम् अर्थद्वयं ते प्रत्ययस्य अंगीकृतं जगदीशेन। तत्र कर्तृत्वं नाम कृतिः। तत्र कश्चन विशेषः वर्तते। तैः उच्यते चैत्रः ग्रामं गच्छति इत्यत्र ति प्रत्यार्थः कर्तृत्वं कृतिः वर्तते, किन्तु अत्र कृतिः प्रधानतया भासते। एवञ्च चैत्रः ग्रामं गच्छति इत्यत्र प्रधानीभूतः यस्तावत् ति प्रत्यार्थः कृतिः तस्मिन्नेव कृतिपदार्थे वर्तमान कालस्य अन्वयः भवति। एवञ्च चैत्रः ग्रामं गच्छति इत्यत्र शाब्दबोधः भवति ग्रामनिष्ठ संयोगजनक व्यापारजनक वर्तमानकालिक कृत्याश्रयः एकत्व विशिष्टः चैत्रः। अत्र प्रधानीभूतः यस्तावत्ति प्रत्यार्थः कृतिः तस्यां कृतौ अत्र वर्तमान कालस्य अन्वयः भवति कर्तृप्रत्ययस्थले। किन्तु चैत्रेण ग्रामो गम्यते कर्म प्रत्ययस्थले कृतौ एव वर्तमान कालस्य अन्वयः। किन्तु सा कृतिः नैव चैत्रेण इत्यत्र तृतीयया प्रोच्यते। तृतीयार्थः कृतिर्नास्ति तन्मते, अपितु गम्यते इत्यत्र ते प्रत्ययेन कर्मत्वं कर्तृत्वं च उच्यते। कर्तृत्वं नाम कृतिः। सा च कृतिः कर्म प्रत्ययस्थले धात्वर्थ व्यापार विशेष्यत्वेन नैव प्रतीयते, अपितु विशेषणतया सा कृतिः कर्म प्रत्ययस्थले प्रतीयते। अतः इदानीं पश्यतु, गम्यते इत्यत्र गमधात्वर्थः संयोगः, स च संयोगः अनुकूलत्व संबंधेन व्यापारे अन्वेति। तस्मिन्नेव व्यापारे ते प्रत्यार्थः कृतिः कर्तृत्वम् अन्वेति जन्यत्व संबंधेन। एवञ्च गम्यते इत्यनेन बोधः भवति कृतिजन्य संयोग जनकः व्यापारः इति बोधः। पुनः ते प्रत्यार्थः कर्मत्वम्। कर्मत्वं द्वेधा अस्माभिः दृश्यते। कर्मत्वं क्वचित् फल रूपं वर्णितं, क्वचित् आश्रयत्व रूपं वर्णितं। यैस्तावत् फलस्य द्वेधा भानम् अंगीक्रियते तन्मते कर्मत्वं फलम्। लाघवं यदिष्यते फलस्य द्वेधा भानम् नेष्यते तदा अत्रापि कर्मत्वम् आश्रयत्व रूपम्। पुनश्च सा आश्रयता कुत्र अन्वेति? प्रथमान्तार्थे ग्राम पदार्थे अन्वेति। कालस्तावत् ते प्रत्यार्थः वर्तमान कालः कुत्र गच्छति? कर्म प्रत्ययस्थले जगदीशमते ते प्रत्यार्थे कृतौ एव गच्छति। यद्यपि कृतिः अत्र अप्रधानीभूता विशेषणतया प्रतीयते, यथा वैयाकरणानां नव्यानां मते पचति इत्यत्र प्रधानीभूते व्यापारे धात्वर्थे कालान्वयः। पच्यते तण्डुलः इत्यत्र फलस्य प्राधान्येपि व्यापारस्य विशेषणत्वेपि गौणीभूते व्यापारे एव कालान्वयः। तदेव तथा एव अत्रापि जगदीशमते धात्वर्थ व्यापार विशेषणतया प्रतीयमाना या कृतिः तस्यां कृतौ एव कालस्य अन्वयः क्रियते। चैत्रेण इत्यत्र ता विभक्त्यर्थः तन्मते कृतिर्नास्ति, अपितु आश्रयत्वम्। अन्वयः कथं भवति पश्यन्तु। इदानीम् अन्वयस्तावत्